ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 21 श्लोका 11। सर्वैः ध्रुव आदिभिः उडुप्रकरैः ग्रहैः च। सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च। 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 पुच्छ आदिकेषु अवयेषु अभिकल्प्यमानैः। पुच्छ आदिकेषु अवयवेषु अभिकल्प्यमानैः। पुच्छादिकेष्ववयेष्वभिकल्प्यमानैः। पुच्छादिकेष्ववयेष्वभिकल्प्यमानैः। सर्वैर्ध्रुवादिभिरूढप्रकरैर्ग्रहैश्च। पुच्छादिकेष्ववयेष्वभिकल्प्यमानैः। सर्वैर्ध्रुवादिभिरूढप्रकरैर्ग्रहैश्च। पुच्छादिकेष्ववयेष्वभिकल्प्यमानैः। त्वं शिंशुमारवपुषा महताम् उपास्यः। त्वं शिंशुमारवपुषा महताम् उपास्यः। त्वं शिंशुमारवपुषा महतामुपास्यः। त्वं शिंशुमारवपुषा महतामुपास्यः। सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन्। सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन्। सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन्। त्वं शिंशुमारवपुषा महतामुपास्यः। सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन्। त्वं शिंशुमारवपुषा महतामुपास्यः। सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन्। सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च। पुच्छादिकेष्ववयेष्वभिकल्प्यमानैः। त्वं शिंशुमारवपुषा महतामुपास्यः। सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन्। सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च। पुच्छादिकेष्ववयेष्वभिकल्प्यमानैः। त्वं शिंशुमारवपुषा महतामुपास्यः। सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन्। सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च। पुच्छादिकेष्ववयेष्वभिकल्प्यमानैः। त्वं शिंशुमारवपुषा महतामुपास्यः। सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन्। सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च। पुच्छादिकेष्ववयेष्वभिकल्प्यमानैः। त्वं शिंशुमारवपुषा महतामुपास्यः। सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन्। सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च। पुच्छादिकेष्ववयेष्वभिकल्प्यमानैः। त्वं शिंशुमारवपुषा महतामुपास्यः। सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन्।